श्रीगणेशाय नमः। श्रीमद्भगवद्गीता अथो गीतार्पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः। श्लोक 15। श्रीभगवानुवाच नादत्ते कस्यचित् पापम् नादत्ते कस्यचित् पापम् नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः न चैव सुकृतं विभुः न चैव सुकृतं विभुः नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानम् अज्ञानेन वृतं ज्ञानम् अज्ञानेन वृतं ज्ञानम् तेन मुह्यन्ति जन्तवः तेन मुह्यन्ति जन्तवः तेन मुह्यन्ति जन्तवः अज्ञानेन वृतं ज्ञानम् तेन मुह्यन्ति जन्तवः अज्ञानेन वृतं ज्ञानम् तेन मुह्यन्ति जन्तवः नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानम् तेन मुह्यन्ति जन्तवः नादत्ते कस्यचित् पापम् न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानम् तेन मुह्यन्ति जन्तवः